ओम श्री परमात्मने नमः। अथ श्री गीता माहात्म्यम् धरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धम् पूज्यमानस्य कथम् भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धम् पूज्यमानो हि गीताभ्यासरतः सदा समुक्तः सुखी लोके कर्मणा नोपलिप्यते महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्भुवत्। गीतायाः पुस्तकैः यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयः योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धव पार्षदैः सहायो जायते शीघ्रम् यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं श्रुतम् तत्राहन्निश्चितं पृथ्वी निवसामि सदैव हि गीताश्रये हन्तिष्ठामि गीता मे चोत्तमं गृहम् गीता ज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहम् गीता मे परमाविद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षरा नित्या स्वानिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनम् वेदत्रयी परानन्दाम् तद्वाथ ज्ञानसंयुता योऽष्टादशजपो नित्यम् नरो निश्चलमानसः ज्ञानसिद्धिम् स लभते ततो याति परम् पदम् पाठे समर्थः सम्पूर्णे ततोऽर्धम् पाठमाचरेत् तदा गोदानजम् पुण्यम् लभते नात्र संशयः। त्रिभागम् पठमानस्तु गङ्गास्नानफलल्लभेत् षडं षञ्जपमानस्तु सोमयागफलल्लभेत् एकाध्यायन्तु यो नित्यम् पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वावसे चिरम् अध्यायम् श्लोकपादौ वा नित्यैः पठते नरः स याति नरता यावत् मन्वन्तरौ वसुन्धरे गीताया श्लोकदशकम् सप्तपञ्च चतुष्टयम् द्वौ त्रीणेकन्तदर्धौ वा श्लोकानायः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीतापाठसमायुक्तः मृतो मानुषतो व्रजेत्
गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां गीतेत्युच्चारसंयुक्तः म्रियमाणो गतिर्लभेत् गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदं गीतामाश्रित्य बहवः भूभुजो जनकादयः निर्धूतकल्मषा लोके गीताया ताः परं पदं गीतायाः पठनं कृत्वा माहात्म्यन्नैव यः पठेत् वृथा पाठो भवेत्तस्य श्रमयेव ह्युदाहृतः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सूत उवाच माहात्म्यमेतद्गीताया मया प्रोक्तं सनातनम् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्री गीतामाहात्म्यं सम्पूर्णम् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्।